शिवबिल्वा अष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वा अष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वा अष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे
शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपरयेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम् शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपरयेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम् शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपरयेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं
महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे
अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रश्च हाच्छिद्रः कोमलः शुभः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्य मेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेय शतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपाप विनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्। शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्म पाप संहार मेकबिल्वं शिवार्पणम्
विशाखै बिल्वपत्रैश्च हाच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्यमेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम् शिवबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयायुधं त्रिजन्मपापसंहार मेकबिल्वं शिवार्पणम् विशाखै बिल्वपत्रैश्च हाच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि ह्योकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो ह्योकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातु अपर्ययेत् सोमयज्ञ महापुण्यमेकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादान मेकबिल्वं शिवार्पणम् लक्ष्म्यां स्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि ह्योकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहार मेकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरव दर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विश्वरूपिणे अग्रतः शिवरूपाय ह्योकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम्।